जय श्रीमन्नारायण ॐ श्रीमहालक्ष्मी नमः वन्दे वन्दारुमन्दारमिन्दिरानन्द कन्दलम् आमन्दानन्दसन्दोह बन्धुरं सिन्दुराननम् अङ्गं हरेह पुलकभूषणा माश्रयन्ति भृङ्गाङ्गने मुकुलाभरणं तमालम् अङ्गीकृता किल विभूतिरपाङ्गलीला माङ्गल्यदास्तु मम मङ्गल देवतायः मुग्धा मुहुर्विदित मुग्धा मुहुर्विदति वदने मुरारे प्रेमा पात्रा प्रणिहितानि गतागतानि मालादृशोर्मधुकरीव महोत्पलेया सा मे श्रियं दिशतु सागर सम्भवायः विश्वामरेन्द्रपदविभ्रमधानदक्षा मानन्दहेतुरधिकं मुरुविद्विषोऽपि ईषन्निषीदतु मयि क्षणमीक्षणार्द मिन्दीवरोदर सहोदर मिन्दिरायः आ मीलिताक्षमधिगम्य मुदा मुकुन्दा मानन्दकन्दमनिमेषमनङ्गतन्त्रम् आकेकरस्थिरकनैनिक पद्मनेत्रं भूत्यै भवन्मेम भूत्यै भवेन्मम भुजङ्गशयाङ्गनाय कालाम्बुदाळी ललितोरसि कैटभारे दाराधरे स्फुरति या तटिदङ्गनेवा माता समस्तजगताम् महनीयमूर्ति वध्राणि मे दिशतु भार्गव नन्दनायः बाह्यान्तरे मुरजितः श्रितकौस्तुभिया हा। हारावळीव हरिनिलया मयि विभाति कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमावहतु मे कमलालयायः प्रप्राप्तं पदं प्रथमतः खलु यत्प्रभावात् माङ्गल्यबाजिमधुमर्दनिमन्मदेन मय्यापते तद्दिहा मन्दरमीक्षणार्थं मन्दालसं चमकरालय कन्यकाय उद्यनुपवनो द्रविणाम्बुधार मस्मिन्न किञ्चन विहङ्ग शिशौ विशन्ने दुष्कर्मघर्ममपनीय चिराय दूरम् నారాయణ ప్రణయిని నారాయణ ప్రణయిని నయనాంబువాతయో దయాత్రృష్టా స్త్రివిష్ట పదం సులభం భజతి फलं भुजं फलं सुलभं भजन्ते दृष्टिप्रहुष्टकमलोदरि दीप्तिरिष्टां पुष्टिं कृपिष्ट मम पुष्कर विष्टर विष्टर्विष्टराय गीदेवतीति गरुडध्वज सुन्दरीति शाकाम्भरीति शिशिशेखर वल्लभेति सृष्टिस्थितिप्रलयकेलीषु संस्थिता या तस्मै नमस्त्रिभुवनैक गुरोस्तरुण्यै श्रुत्यै नमोऽस्तु शुभकर्मफल प्रसूत्यै रत्यै नमोऽस्तु रमणीयगुणार्णवायै शक्त्यै नमोस्तु निकेतनायै नमोस्तु पुरुषोत्तम निकेतना वल्लभायै नमोऽस्तु पुरुषोत्तमा वल्लभायै